రాధకృష్ణ ఓం శ్రీ గురుభ్యో నమః. నారాయణీయం 89వ దశకం. వృకాసురవతం భృగు పరీక్షణం చ. ట్యూన్. ఫస్ట్ శ్లోక సాంద్ర 1, సెకండ్ మోక్షాబ్ది, థర్డ్ కల్లిత, 4, 5, 6 సాంద్ర 1, 7 భవంతమయ, 8, 9 మోక్షాబ్ది, 10 సాంద్ర 1. रमा जाने जाने यदि तव भक्तेषु विभवो न सत्यः सम्पत्यस्तदिगमद कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीयेच्युतिगता सत्यः प्रसादर्शितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति पदकष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन् सगुनिजः स तु नारदमेगता त्वरिततोषमपृच्छतदीश्वरं सजदिदेशगिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तप्त्वा घोरं सकलगुपितस्तप्तमधिने शिरश्चित्वा सत्यः पुरहरमुपस्थाप्य पुरतः अधिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्बव्रे भवति विमुखानां वसुपतिः मोक्तारं बन्धमुक्तो हरिणपदिरिव भ्रातृवत्सोतरुद्रं दैत्याद्भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वं दूरादेवाकृतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ इत्थं त्वद्वाक्यमूढ शिरसि कृतकरसोपदच्छिन्नपादं भ्रंशो ह्येवं परोपासितुरपि जगत् शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकिटवासिनस्तापसाः त्रिमूर्तिषु समातिशन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादरातुदितरुद्धरोषे विदौ हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वामगात् सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नतिपतेन मुदोक्तितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमिध्यवादीः निश्चित्य ते सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिर्वहैर्बन्दिभिरिव स्तुतं विष्णो सच्चित् परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परीतापश्रान्तै पवनपुरवासन् परिभजे. श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. राधे कृष्ण.